इष्टाविशिष्टमतयोऽपि यया दयाद्रदृष्ट्या त्रिविष्टपदं सुलभं लभन्ते। दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टा पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः। दद्याद्दयानुपवनो द्रविणाम्बुधारा अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे। दद्याद्दयानुपवनो द्रविणाम्बुधारा अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे। दुष्कर्म घर्ममपनीय चिराय दूरम् नारायण प्रणयिनि।